మాత్రే నమ రోజు మూడేసి శ్లోకాలు చొప్పున సౌందర్యల హరి అందరం నేర్చుకుందాము నేను మూడు శ్లోకాలు పాడి వినిపిస్తాను ముందుగా ధ్యాన శ్లోకము యుక్త శ్రీంకార శ్రీంకారూడార్ధ మహావిభూత్య ओङ्कारमर्मप्रतिपादिनिभ्यां नमो नमः श्रीगुरुपादुकाभ्या मृणालीमृद्वीनां तव भुजलतानां चतुर्भिः चातो सौन्दर्यम् सरसिजभवस्तौति वदनैः न केभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पण धिया नखानामुद्योतैर्नवनलिनरागं विहसताम् ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया कमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षारसजणम् समं देवी पीतं स्तनयुगम् तदेवं नः खेदं हरतु सततं प्रस्नुतमुखम् यदालोक्या शङ्काकुलितहृदयो हासजनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन झटिति श्रीमात्रे नमः